Hello everyone, today we are going to do the page number 24 of the book Sugam Sanskritam Bhag 1. Let us start. चतुर्थः पाठः तौ एतौ ते एते युवाम् आवाम्. एषः बालः अस्ति. एतौ बालौ स्तः. एते बालाः सन्ति. एतौ कौ स्तः. एतौ वैद्यौ स्तः. तौ कौ स्तः. तौ रुग्णौ स्तः. ते तिष्ठतः. तौ तिष्ठतः. ते के स्तः. ते अपचारिके स्तः. ते यच्छतः. एते के स्तः. एते औषधे स्तः. एते मधुरे स्तः. एतौ सिंहौ धावतः. तौ सिंहौ धावतः. एते महिले गायतः. ते महिले गायतः. एते चक्रे चलतः. ते चक्रे चलतः. थैंक यू.